सा च कला पुनः चित सूर्ये चित सूर्ये प्रविलीयते। तस्य चित्कलायाः एव भवति, तदानीं भवति अमा रात्रिः। तो समरसा अस्यां च स्थितौ प्रागुक्ता प्राणापानयो समरसा स्थितिस्तदानीम् अन्तर्गता भवति, या खलु मातृमूर्तित्वेन आगमेषु प्रसिद्धा। तत्र तस्य नाम प्राणापानयोः सामरस्यं, प्राणापानौ ग्रसननिरतौ यो मिथो ग्रासस्, मिथयोः प्राणापानयोः ग्रासः यस्मिन् दशायां भवति तदानीं तत्सर्वम् अन्तर्गता भवति। तत्र तस्यैव नाम मातृमूर्तिः। मातृमूर्ति प्रमात्र प्रमेययोराधारभूता मूर्तिः मातृमूर्तिः। प्रमिति प्रमाण व्यवहारयोः आश्रयः यः प्रमाता तस्य मूर्ति स एव तत्र एवं उपलभ्यते। तां पुरस्कृत्य मातरम, हाँ जी, नारायण मातरम स्तौति। पठ्यतां जी देवी जी ग्रंथः वर्तते ये बोबी भट्ट जी। जी प्रणाम मेन्द्र स्वामी चरण। नारायण जी स्वामी वर्तते स्वामी चरण। ओम ओम ओम। देवी तद्वयकला विमिश्रणात्, देवी तद्वय कला विमिश्रणात्, सामरस्य पदमेति या स्थितिः, सामरस्य पदमेति या स्थितिः, बिंदुनाद समवेद्य वेदका, बिंदुनाद समवेद्य वेदका, अंतर्गता हि तव तत् मूर्तिरत्र सा। अंतर्गता हि तव मूर्तिरत्र सा। हे देवी तद्वय कला विमर्शित, कलाद्वयं सोमसूर्ययोः प्राणापानयोः, तत्र कलाद्वय विमर्शना। तत्र जात्येकवचने यद्यपि कलाः सोमस्य 16 और चन्द्रमसः 12 कलाः भवन्ति, तो उभयोः यत्र विमर्शनं भवति, यत्र विमिश्रणं भवति, तस्य विमर्शनेन समरसी भावेन सामरस्य पदम् इति। द्वयकला कलाद्वयोर् यत्र परस्परं विमिश्रणं भवति तत्र सामरस्य पदं प्राप्यते। तो यस्मिन् स्थितौ सामरस्यं तत्र बिन्दुनाद समवेद्य वेदका अंतर्गता। बिन्दुनाद विभागः तत्र नावशिष्यति, वेद्य वेदक विभागश्च तत्र नावशिष्यति। तत् सर्वं भगवत्याः यस्मिन् मूर्त्यां तत्सर्वम् आत्मसात् क्रियते। बिन्दुनादयोः समष्टि बिन्दुर्भवति नादात्मकः और तत्र अर्थात्मकः नादः भवति शब्दात्मकः। नादः भवति प्रकाशः, प्रकाशः और विमर्शांशः, बिन्दुर्भवति प्रकाशांशः। वेद्यं यत्किमपि प्रमेयजातं तत्र अहंता अतिरिक्त अहंतायाः यत्र अतिरेकः तत्र वेद्यः, यत् तत्र भवति वेदकः, और इनन्तायाः अतिरेकः भवति वेद्यः। तत् सर्वं विभागः तत्र अन्योन्य प्रतियोगित्वं यः भेदः वर्तते तत्तु अस्मात् पूर्वतरदशायां भवति। शुद्ध विद्याम् आरभ्य शिव पर्यन्तानामेव अहन्तेदन्तयोः तारतम्यं भवति। किन्तु भगवत्याम् अंतर्गता हि तव मूर्तिरत्र सा, यस्मिन् तत्सर्वं प्रविलाप्यते, यत्सर्वम् आत्मसात् क्रियते, कवलीक्रियते। कवलीकारः भवति कवलनं, तत्र भवति चर्वण उद्योगावभासन चर्वण अलङ्ग्रासः। यथा जनैः व्यञ्जनम् एकं ग्रासः मुखे न्यस्यते और तत्र स तु ग्रासः शरीरेण ऐक्यं प्राप्नोति। एवमेव योगिभिः यद्वा भगवत्याः तत्सर्वं
नाबिन्द्वात्मकं कलाद्वयात्मकं तत्सर्वं यत्किमपि प्रपञ्चे अन्तर्भूतं तत्सर्वं भगवती स्वस्मिन् प्रविलापयति। तो यस्यां मूर्त्यां तत्सर्वं प्रविलीयते सा मूर्ति हे देवी अत्र सा एव मूर्तिः, सा एव तव पारमार्थिकी मूर्ति। यदि तत्र एवं नादबिन्दु इत्यादि अतीत दशायां वेद्य वेदक भाव विवर्जिता कश्चित् मूर्तिः नाम कश्चित् तत्र करपाद सावयवत्वं तत्र न भवितव्यम्। मूर्तीनां यत्र वेद्य वेद विभागे सति एव सावयवत्वं भवति। तो एषु भेदेषु प्रविगलितेषु सत्सु यत् अवशिष्यते सा मूर्तिः शुद्ध ज्ञप्ति मात्रा चिन्ह मात्रा सा मूर्तिर्भवति। स्वप्रकाश स्वसंविदाकारतया अवस्थितिः या मूर्तिः सा तव मूर्तिः। एवं भविष्यति अस्य पदसंगतिः। शोभनम् भट्ट जी। जी स्वामी चरण। सम्यक् अस्य अर्थः अन्वयः सम्यक् अधिगतम्। जी स्वामी चरण। अस्य हे देवी तद्वय कला विमर्शना तयोर्दयोः सोमसूर्यरूपयोः प्राणापानयोः कलानां परस्पर विमिश्रणात् या प्राणापानयोः स्थितिः सामरस्य पदं समरसत्वमेति। तत्र एवं मूह्यते प्रक्रियादशायां यदानीं प्राणः बहिर्निर्गच्छति पूरक तत्र रेचकेन तदानीं भवति सोमः, सोमकला षोडशात्मक। यदानीं पूरकं भवति तदानीं भवति सोमः, तदानीं भवति सूर्यः। उभयोः सामरस्य स्थितिर्भवति। एकस्तु बहिर्भवति यत्र प्राणः अस्तमेति और अपानः उदयति तद्भवति बहिः नासातः 12 अंगुलं बहिः। अपराः भवति अस्य कृते तन्त्रसारे इदानीं वयम् अस्माभिः तन्त्रसारे अधीतं, स्वच्छन्दे अधीतं। तत्र सार्धद्वय त्रुटिषु सपाद एक त्रुटिः भवति प्राणापानयोः सन्धिस्थाने, प्राणापानयोः अपानप्राणयोः सन्धिस्थाने, और अपरा त्रुटिः सार्ध सपाद त्रुट्यात्मकं भवति तत्र कालः मात्रा अपानप्राणयोः सन्धिस्थाने। तो तत्र भवति उभयोः सामरस्यं। वेद्यवेदकयोः बिन्दुनादयोः सर्वेषामेव तत्र किं भवति समाहारः सामरस्यं भवति। अत्र समाहित साधक विग्रहे या मूर्तिः, तो ये शान्ताकारं भुजगशयने इत्यस्य पाठस्य ध्यानश्लोके किं वर्तते, योगिभिर्ध्यानगम्यम् भवति न वा? भवति स्वामीचरण। योगिभिर्ध्यानगमं। तत्र शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् इति जनैः केवलं श्लोकमात्रं पठ्यते। ध्यानश्लोकस्य अर्थः यदि कश्चित् विचारयेत् तत्र योगिभिर्ध्यानगम्यं। योगिनः प्राणायामेन प्रत्याहारेण तदनन्तरं धारणया ध्यानपूर्वकं यां मूर्तिम् उपलभन्ति क्व स्वहृदये तद्भवति भगवतः विष्णोः मूर्तिः। एवमेव इहापि योगिभिः प्राणापानयोः सामरस्यं विधाय और यत्र नादबिन्दोरैक्यं विधाय और बिन्दुनादयोः वेद्यवेदक भावं यत्र आत्मसात् क्रियते योगिनां हृदि अंतर्गता ही तव मूर्तिरत्र सा मूर्तिः केवलम् एक स्तुति वर्तते। प्रत्याहार ध्यान समाधि स्थिति भाजां योगिनां अंतर्हृदि मृज्ञां। योगिभिः अंतर्हृदये अंतर्मुखतया तत्र निरुद्ध बहिप्रसर्वतां योगिभिः स्वहृदये या मृग्यते प्राप्यते अन्विष्यते तादृशी भगवती। यहापि महाकविना अंतर्गता ही तव मूर्तिरत्र सा एव तव पारमार्थिकी मूर्ति। तो तत् कथम एवं ज्ञायते? आगमशास्त्रात्। तत्र लौकिक प्रत्यक्ष विषयत्वाभावात् तत् येन केनापि अधिगन्तुं द्रष्टुं वा न शक्यते। आगमवचो अत्र समाहित साधक विग्रहे विग्रहस्य अभ्यन्तरे तव मूर्तिः यत् स्वरूप तव स्वरूपं ही आगमशास्त्र प्रसिद्धौ, अर्थात् सा एव भगवत्याः
हे भगवती तव पारमार्थिकं रूपम्। लौकिकं तु तत्र वर्तते शुम्भादिदैत्यादीनीं शीतांशुतुल्यप्रभां किं ध्याये। सरस्वत्याध्यानं किं वर्तते बॉबी जी? जी स्वामी चरण। शीतांश तुल्य प्रवाम घोरी देह समुद्भवाम त्रिजगताम आधारभूतां मा पूर्वामत्र सरस्वती मनुभजे शुंभादि दैत्यार्दिनीम्। पूर्वामत्र सरस्वती मनुभजे शुंभादिदैत्यार्दिनीं। शुंभादिदै सा सरस्वती शंखं चक्र गदेषु चाप परिगान शूलं भुजुण्डीं शिरः इत्यादि अनेक बाहुवती भगवत्याः आद्याया मूर्तिः वर्तते। शंखं चक्र प्राण घंटाशूल हलानि शंख मुसलैः इत्यादि या मूर्तिः यादयः मूर्त्या ध्यान श्लोकोक्ता मूर्तयः भवन्ति। तत्र स्थूल स्थूला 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 मूर्तिः ततोपि समाहित साधक विग्रहे या मूर्तिः स्वात्मा भेदेन या मूर्तिः या साध्यते सा मूर्तिर्भवति पारमार्थिकी मूर्ति। तस्याः तां मूर्तिम् उद्दिश्य अत्र स्तूयते आगमशास्त्र सा तव मूर्ति स्वरूपम ही आगमशास्त्र प्रसिद्धौ सा। तो सबीज समाधौ समेषां सर्वेषां बाह्य विषयाणां भस्मीकरणेन प्रलयवह्निरूपया ध्यातव्या शक्तिरूपया त्वया ग्रस्त प्राणापान मंडलया स्थितिर्लंबिता ध्यातुः सा प्राणे प्राणरूपे धामनि अधिष्ठाने दश सप्तधा सती आश्रित गुरुक्रमा तव मूर्ति स्फुरति। तो येषां हृदये या मूर्ति स्फुरति सा कीर्ति कीदृशी सा दश सप्तधा दश दश सप्तधा सप्तवारं दश यद्वा दश सप्तधा कति सप्तति यद्वा सप्तदश। तो गुरुक्रमाश्रिता यतो हि गुरोः पर भगवत्याः और स्वात्मनः परमेश्वरेण ऐक्यं भवति तद् अतएव सा तव तादृशी मूर्तिः स्फुरति। सप्त तत्र दश दश इति संख्यायां प्रथमावरणे श्रीरूपाया गिरिजारति महीरूपायाः तिस्रः मूर्तयः, द्वितीयावरणे रिद्धिरूपायाः तव समृद्धिकान्ति मदनावती मदद्रव। अत्र वासो तत्र प्राणापानयोः सन्धिस्थाने किं किं वदति नादः नादात्मिका भगवती गणेशा भिन्ना गणेशेन अविनाभावभूता। तत्र प्रोक्तं गणेशस्य दशविधात्वं प्रोक्तं। तत्र दशरुद्राः किं गणेशस्य भगवतः गणेश ग्रह नक्षत्र योगिनी राशिरूपिणीं देवी मंत्रमयीं नौमी मातृकां पीठरूपिणी इति स्तोते तत्र शतरुद्र इति संख्यया समन्वीयते। तो भगवती एव गणेश रूपं बिभर्ति। शक्तिजनमा गणेशः इत्यस्य अयमेव अर्थः श्रेष्ठतरः यत् शक्ति प्राधान्येन एव गणेशस्य शक्तिरूपेणैव गणेशस्य पूजनं भवति। तो गणेशस्य एकः विद्यागणपति ध्यानं वर्तते। रामस्वामी महाभागा नारायण एकः विद्यागणपति ध्यानं वर्तते। जी संपदा। अधस्तात् वनिताकारः। अच्छा जी संपदा। तत्र भगवान् गणेशः मुखं तु तत्रैव वर्तते किरीवदनं हस्ति जी जी मुखं जी वर्तते जी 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 द्विभाष्यः जी किन्तु जी अधस्ताद् वनिताकारः देव्याकारः। जी जी गणेशः वस्तुतः गणेशरूप एव भगवती वर्तते। यस्य व्याख्यानं गणेश ग्रह नक्षत्र योगिनी राशिरूपिणीं देवी नौमि मातृकां पीठरूपिणी। अस्य श्लोकस्य व्याख्यानावसरे अनेन भास्वरानन्दनाथेन अतीव तत्र रमणीयम् इहापि वर्तते। कौलमार्गानुसारी व्याख्या वरिवस्या रहस्य यद्यपि अस्मिन् किं नाम योगिनी हृदये वर्तते तथापि ततोपि अस्य तत्र किञ्चित् श्रेष्ठतरा व्याख्या प्रतीयते। तो अनेन व्याख्यात्रिणा प्राणापानयोः सन्धिस्थाने या यत् अग्निर्वर्तते प्राणापानयोः सन्धिस्थाने प्राणमण्डलं सूर्यमण्डलं चन्द्रमसि चन्द्रमण्डलं वह्नौ वह्निमण्डले वह्निमण्डलात् ऊर्ध्वं भवति भगवती गणेशरूपेण यद्वा नादाकार नादरूपेण गणेश नाद यद्वा
विमर्श रूपिणी भगवती जी तद्रव जी जी स्वामी। अत्र सप्तधा सती आश्रित गुरुक्रमा तव मूर्ति स्फुरति। तो प्राणधामनि अधिष्ठाने सप्तदशधा मूर्ति कथम अस्य संगति गणेश यंत्रम पुरस्कृत्य अनेन विदुषा साधिता। जी जी तो तत्र प्रथमे वर्तते प्रथमे वर्णे श्री श्रीपति गिरिजा गिरिजापति रधिरधिपति महिमहीपति चतुष्कम। जी जी द्वितीये रिद्ध्यामोद समृद्धि प्रमोद इति सप्त। तृतीये अष्टौ ब्राह्म्यादिदेवताः। अत्र केवलं चामुण्डा इति स्थाने चण्डिका इति गणनायिकी पद्धत्यां चामुण्डा इति स्थाने चण्डिका वर्तते। जी जी चामुण्डा महालक्ष्मी रूपा। एवं सप्तमूर्तयः अष्टौ वा मूर्तयः एवं स्तौ आहत्य भवन्ति सप्तदश। तो आश्रित गुरुक्रमात् ध्यातुराविर्भवन्ति इति यावत् गुरुक्रमम् आश्रित्य यः भगवतीं स्तौति यदवा ध्यायति तस्य पुरतः यस्य तस्य अंतरंगे भगवत्याः एवं विधा मूर्तिः स्फुरति। सा च जी मूर्ति जी विद्या गणपति रूपिणी। तो तत्र इमम् आगमोक्तमर्थं प्रकटीकुर्वन् ध्यानोपनतां मातरं स्तौति। लीढा भानुशशिमण्डला स्थितिः। लीडभानु शशिमण्डला स्थिति। लीढा भानु च लीढभानु इति पाठः समीचीनः। लीढभानु शशिमण्डला स्थितिः लम्बिता लीड प्रलयवन्निना त्वया। लम्बिता प्रलयवन्निना त्वया। प्राणधाम्नि दश सप्तधा सती। प्राणधाम्नि दश सप्तधा सती। मूर्तिराश्रित गुरुक्रमा शिवे। मूर्तिराश्रित गुरुक्रमा शिवे। भानुशशिमण्डला मण्डलं लीढा यस्मिन् स्थितौ भानुमण्डलं शशिमण्डलं च लीढम् आत्मसात् कृतम्। और लंभिता प्रलयवग्निना त्वयि लंभिता उपलंभिताः स्पृष्टा आश्लिष्टा प्रलयवह्निना कालाग्निरुद्रेण या मूर्तिः त्वया श्लिष्टा प्राणधाम्नि प्राणात्मिका सती सा सप्तदशधा सती मूर्तिः गुरुक्रमाश्रिता सा मूर्तिः सप्तधा वर्तते सप्तदशधा वर्तते। तो दश सप्तधा अर्थात दश सप्तधा सती। तो ये प्राणे अधिष्ठाने दश सप्तधा कृति भगवत्या मूर्तिः। इहापि तत्रापि प्रलयवह्निना तत्र वह्निः अग्निमन्युं प्रदुनुदन् परेषां अथर्वणश्रुतिः वर्तते। वाञ्छाकल्पलता स्तोत्रे ये अत्र अग्ने मन्युन् प्रतिनुदन् परेषाम् अत्रापि कालाग्निरुद्र एव तावत् अभिष्टुतः। यो माम् अग्ने भागिनं सन्तपदा भागं चिकीर्षति। यो तत्र अजैष्माद्यास नामजा भूमो भूमानागसो वयं जागत स्वप्न संकल्पः पापो यं दुष्मस्तंसरिच्छ यो नो देशितं तम ऋच्छतु इत्यादि मंत्रेभ्यः प्रलय कालाग्निरुद्र एव तत्र अभिष्टुतः। भानु शशिमण्डला मंडला यया स्थित्या आलीढा लीढा आत्मसात् कृता कबलिता यया प्रलयवह्निना त्वया। प्रलयवह्नि तत्र दीपशिखा तत्र वह्नेः ज्वाला शिखा इति तज्जिह्वोपमा भवति। सप्तजिह्वाः अग्निः तेन त्वया प्राणधाम्नि दश सप्तधा सति। अत्र प्राणधाम्नि इत्यत्र सूक्ष्मलिङ्गपुर्यष्टकाकारा अपि भगवती वर्तते। सूक्ष्म तत्र सूत्रात्मरूपिणी भगवती वर्तते इत्यपि अत्र अर्थः ऊहितुं शक्यते। सप्तदशः ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि मनबुद्धिः
और पंच प्राणाः एवं सूक्ष्म ब्रह्मांड व्यापिनी व्यापकम यत् सूत्रात्मा वर्तते तदवच्छिन्ना तदवच्छिन्न चैतन्यात्मिका भगवती गुरु मूर्तिराश्रित गुरु क्रमा शिवे तादृशी या भगवती मूर्ति पुरा या मूर्ति प्रोक्ता सा मूर्ति तदंतर्गता वेद्य वेदक भावः यस्मिन् अंतर्भूतं सा मूर्ति एव भवत्याः पारमार्थिकं रूपम् किंतु लंबिता प्रलयवन्निना प्राणधामनि दशसप्तधा सति प्राणधामनि प्राणम आहत्य मूर्तिराश्रित गुरुक्रमा शिवे सबीज समाधौ अत्र सर्वे अस्ति अस्य पदसंगति सम्यक् जाता क्यों भवी जी नहीं स्वामी जी जाता एवं अस्य देखो अस्य अन्वयः अस्य अन्वय इत्यस्य ये भवति ट्रिग् भवति सर्वादौ हे शिवे संबुध्यन्तम् आश्रित गुरुक्रमा मूर्तिः दशरथधा सति प्राणधाम्नि तव आश्रित गुरुक्रमा मूर्तिर्भवति कीदृशी मूर्तिः यत्र यस्यां स्थितौ यद्वा स्थितिलंबिता भानुशशिमण्डला मण्डलयोः प्रलयवह्निना यत्र आत्मसात् कृत प्रलयवह्नि भग्नि जिह्वाभिः या स्थितिः लीढा भानुमपि आत्मसात् करोति लिहति और भानुः अपि यया लीढा शशिश्च लीढः तादृशी या भवत्याः प्रलयवह्नि रूपिण्या त्वया भानुः अग्नि सूर्यमण्डलम् और चंद्रमण्डलम् यस्मिन् स्थितौ लीढा आत्मसात् कृतं लिह लिह भवति लिह आस्वादनं लिह आस्वादनार्थं धातु भवति लिह जी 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 समझना असली आस्वादन है लिह लीढ ये लीढ जी जी जिसमें निष्ठायां लीढ लीढ भानुमण्डलाया भवत्या स्थितिः सा स्थितिः सप्तदशधा सति तां गुरुक्रमम् आश्रित्य हे शिवे सा तव मूर्ति का मूर्ति का या पुरा अस्मिन् अंतर्गता हि तव मूर्तिरत्र सा त्वत्र स्थूल विग्रहात्मिकां मूर्तिं व्यावृत्य सूक्ष्मां पारमार्थिकीं मूर्तिम् अत्र स्तौति श्रवणम् स्वामी चरण हे शिवे सबीज समाधौ सर्वेषां बाह्य विषयाणां प्रविलापनेन प्रलयवन्निना प्रलयवन्यरूपया त्वया लीढभानु शशिमण्डला ग्रस्त पानापान मंडला तो भगवती आदौ किं रूपं वा साधयति प्रलयवन्निः कालाग्नि रुद्र रूपिणी भवति प्रलयवन्नि कालाग्नि महासम्मर्ताग्नि रूपेण भगवती सूर्यमण्डलं चन्द्रमण्डलमपि स्वस्मिन् प्रविलापयति भवता कदाचित् ये श्रीमद्भागवतं ये श्रीमद्भागवतस्य 12 स्कन्धे अस्य वर्तते अस्य निरूपणं वर्तते इदानीं सूर्य 12 आतपेभ्यः सम्पूर्ण पृथिवी शुष्क गोमयाकारा भवति तदानीं महासम्मर्तकाग्निः पृथिवीं दहति संपूर्णं सृष्टिप्रपञ्चं भस्मसात् करोति तदनन्तरं भवति किं ये प्रलय संवर्तक मेघेभ्यः बहु वृष्टिः क्रियते तस्मिन् सर्वं प्रविलीयते स च मेघः सा च सृष्टिः तत्र द्रवत्वम् आपन्नाः प्रलय कालाग्निरुद्रे प्रविशते अत्र तस्यैव आगमिकः पर्यायः प्रस्तूयते लीढ भानुशशिमण्डला ग्रस्तप्राणापानमण्डला या स्थितिः यस्मिन् प्राणः अस्तमेति अपानश्चास्तमेति सा स्थितिः लंबिता प्रापिता सा प्राणधान चिदग्निना अत्र प्रलयवह्निः अपि चिदग्निर्भवति तो चिदग्निना प्राणापानयोः युगपद्देव ग्रासः कृते सति प्राणधाम्नि प्राणरूपे अधिष्ठाने सप्तदशधा सति
आश्रित गुरुक्रमा अथवा गुरूणां क्रमः भवति अत्र तव मूर्तिः स्फुरति तत्र नाडी इत्यादि अन्वयेन गुरुक्रमः तत्र सर्वं व्याप्नोति ब्रह्माण्डजातं व्याप्नोति अतएव सूत्रात्मनापि गुरूणां स्थितिः सम्यक् अत्र तस्यापि संगतिः शक्यते सप्तदशमूर्तयो ध्यातुः स्फुरन्ति सप्तदशमूर्तयः ध्यातुः स्फुरन्ति सप्तदश प्रकारा मूर्तयः स्फुरन्ति एवं समाधौ स्वरूप प्रकाशनेन स्वाश्रितान् परानुकम्पया अनुगृह्णासीति तत्र स्वयमेव समाधिदशायां यतोहि तत्र पूर्वमेव वेद्यवेदविभागः अत्र प्रविलीनं तो प्रविलीने वेद्यवेदविभागे प्रविलीने स्वसंविदाकारतया यावस्थितिर्भवति तत्र भगवती स्वयं स्वात्मानम् आश्रितान् अनुकंपया अनुगृह्णासि अर्थात स्वयं कलन व्यापारवती स्वयं स्वात्मानम् आविष्कुरुते तो कलन व्यापारवती परतत्व रूपा महाकाली स्तूयते उपासकस्य इष्ट महाशक्तिबोधेन उपासकस्य इष्ट महाशक्तिबोधेन संगृहीत स्थिति विसृष्टि विषया शक्तियो महाशक्तिकृता संभवन्ति ताश्च यथाक्रमं सुषुप्ति स्वप्न जागरणेषु त्रिसृषु दशासु प्रसारिता अपि निर्बीज समाधौ सुषुप्त्यादि धामत्रयादुत्थाय तुर्यचित्पदे महाशक्ति रूपे उपासकलये सदी लीनाः भवन्ति इति आगम प्रसिद्धमर्थम उपवर्णयन् मातरं स्तौति एतावता ये भगवत्याः योगिनां हृदये विमृश तत्र योगिनां हृदये सिद्धानां हृदये भगवत्या यादृशं रूपं स्फुरति तादृशं रूपं स्तुत्वा इदानीम् अवस्थानां तुर्यरूपं भगवत्याः तुर्यरूपं तुर्यचित्पदं तुर्यातीतरूपं पंचावस्था परम रूपम इदानीं स्तौति आगम प्रसिद्धम उपवर्णयन् स्तौति इष्टबोधकृतशक्तयस्त्वया इष्टबोधकृतशक्तयस्त्वया समरिति स्थिति विसृष्ट सदमसु संगृति स्थिति विसृष्ट सद्मसु तुर्यचित्पदमयुः प्रसारिता तुर्यचित्पदमयुः प्रसारिता सुप्तितः प्रभृतिधामसु त्रिषु सुप्तितः प्रवृत्तिधामसु त्रिषु मेयमात्रिमिति लक्षणं कुलम् मेयमात्रमिति लक्षणं कुलम् प्रान्ततो व्रजति यत्र विश्रमम् प्रान्ततो व्रजति यत्र विश्रमम् तत्र तत्पदं तव तुरीयमम्बिके तत्पदं तव तुरीयमम्बिके यन्महद्भिरनुपाख्यमिष्यते यन्महद्भिरनुपाख्यमिष्यते अवस्थानां क्रमाणां और धामानां त्रिषु धामसु इष्टबोधकृत शक्तयस् त्रिषु धामसु मात्रमेय मिति लक्षणी धाम कुलेषु और प्रांत यत्र ये कथि जाता येषाम् अन्वयेन भगवत्याः यत् तुरीयं रूपं तुरीयम् अत्र एभ्यः अतीतं रूपम् इति ऊहनीयम् यतो इष्टबोधकृतशक्तयाः संगृतिः सृष्टिः अत्र विशिष्टिसद्मसु नाम अत्र केवलम् अर्थक्रमः अत्र सृष्टिस्थिति संहार इत्येव भविष्यति तो सृष्टि स्थिति विशिष्ट सृष्टि स्थिति संहृति स्थिति विसृष्टि और उपाख्य अनाख्य उपाख्य अनुपाख्य और भाषा इत्यस्य वर्णनम अग्रे त्रिसप्ततितमे भाषा इत्यस्य भविष्यति चराचरा अचरुभिर्भेदितैः मुद्रया च यदुपासनं तव तावकी क्रमतया स्फुटाकृतिः हि क्रमरूपेण भगवती एव अत्र स्वात्मानं दर्शयति
तत्र सर्वादौ क्रमः इष्टबोधकृतशक्तयस्त्वया इष्टबोधेन भगवत्याः इष्टस्य बोधः क्रियते याभिः ताभिः सा शक्तयः ईदृशी भवन्ति संहृति स्थिति विशिष्ट सद्मसु तत्तत् क्रमानुरोधेन तत्तदाकारतां प्राप्नुवन्ति। तत्र अन्यापि क्वचित् संहृति इत्यस्य ज्ञानप्राधान्येन स्थितेः इच्छाप्राधान्येन सृष्टि इत्यस्य क्रिया प्राधान्येन केचित्सु समन्वीयते केचित्सु तुर्यचित पदमयुः प्रसारिता तुर्यचित मयुः अयुः अच्छा अयुः प्राप्ता तुरीयचित पदाः साधक वृत्तवर्ण तत्र तुरीय पदं प्राप्तस्य साधकेन प्रसारितानां तान् व्याप्नोति सृष्टि इत्यादि सदमसु स्वात्मानं त्रिषु चतुर्थः तैलवदासीच्यः इति लिखितम्। त्रिषु चतुर्थः चतुर्थीम् अर्थात तुरीय पदं प्राप्तः साधकः सुषुप्त्यवस्थां तृतीय भोक्ता वीरेशः एवं तृतीय स्वप्न जागृत सुषुप्तीनां भोक्तृत्वं भवति तदतीतस्य तुरीय पदं प्राप्तस्य वीरस्य वीरः विमर्शं मीरयति इति वीरः तुरीयचित् पदमयुः प्रसारिता सुप्तितः प्रवृत्ति धामसु त्रिषु धामसु सुप्तितः प्रवृत्ति सुप्तिम् आरभ्य अत्र विश्रांति स्थानं सुषुप्त्यवस्था मन्यते। सुषुप्त्यवस्थायाः तत्र कारणमल संबन्धात् कारणमलस्य एव आपाततः सृष्ट्यादि हेतुत्वं परम कारणत्वं स्वीक्रियते आगमिकैः शैवागमिकैः ईश्वर प्रत्यभिज्ञा दार्शनिकैः अतएव सुषुप्ति प्रामुख्येन सुषुप्तितः प्रवृत्ति यद सुषुप्तितः प्रवृत्ति सुषुप्तेर उत्तरवर्तिनम् एवं सुप्तितः प्रवृत्ति आदौ सुप्तिः तदनन्तरं स्वप्नावस्था तदनन्तरं जागृतावस्था। तो अत्र सुषुप्तिः स्थानीया संगृतिः इति आदौ लिखितं स्वप्नावस्था स्थितिः मध्ये और विशिष्टिः तृतीया। तो एषु स्थानेषु तुरीयचित् पदम् अयुः तुरीयचित् पदं प्राप्ताः तत्र लीनाः साधकानां वृत्तयः ताभिरेव इष्टबोधकृतशक्तिभिः त्रिषु धामसु येषां प्रसारः भवति अथवा एभ्यः निर्बीज समाधौ अत्र सुषुप्ति स्वप्न जागृत अवस्थासु प्रसारिता अपि निर्बीज समाधौ अवस्था त्रयोपहितात् तुर्यं चतुर्थं चित्पदं निर्बीज समाधि तत्र मातृका चक्र विवेक रीत्या तु तुर्यातीत दशा भवति अरसदृशी अरः भवति यथा रथे किं भवति नाभिः रथनाभा विवाराः तो नाभिस्थानीया भवति तुरीयातीत अवस्था और अरस्थानीयाः भवन्ति जागृत स्वप्न सुषुप्ति तुरीयावस्था चत्वारवस्था। तो एषु एव तत्र भ्रमणं भवति किन्तु तुरीयातीत अवस्था यथावत् भवति। तो यः साधकः भगवत्याः तुरीय अवस्थायां सन्निधिं प्राप्तः ततः इतरासु अवस्थासु सृष्टि स्थिति और सृष्टि संहार और अनाख्य अनुपाख्य इति दशासु प्राप्तः तान् प्राप्ताः प्रसारिताः अवस्थासु एव त्रिषु धामसु स एव तस्य एव शक्तिभावं प्राप्तस्य एव भगवत्याः भावं प्राप्तस्य व्युत्थानदशायां तस्य प्रसरः भवति इत्येवस्य निगूढोऽभिप्रायः। पुनरपि प्रकारान्तरेण निर्बीज समाधिमेव उपवर्णयन् मातरं स्तौति। अस्य पूर्वं तत्र सबीज समाधि दशायां योगिनां हृदये वेद्यवेदकनादबिन्दु इति विभागस्य प्रविलये सति लये सति यादृशी मूर्ति भगवत्या शुद्ध विमर्शात्मिका मूर्ति स्फुरति
सा एव मूर्तिः हे भगवती भवत्याः पारमार्थिकं रूपम् इति कृत्वा स्तुता। इदानीं निर्बीज समाधौ तस्य निर्बीज समाधि दशायाः अधिष्ठात्रीत्वेन भगवती स्तूयते। मेयमात्रमिति लक्षणं कुलं मेयमात्रमिति लक्षणं कुलं प्रान्ततो व्रजति यत्र विश्रमम् प्रान्ततो व्रजति यत्र विश्रमम् तत्पदं तव तुरीयमम्बिके तत्पदं तव तुरीयमम्बिके महद्भिरनुपाख्यमिष्यति। जन्महद्भिरनुपाख्यमिष्यते। अवस्थात्रय, क्रमत्रय और सुषुप्त्यादि धामः मात्रमान मेय इति तिकम् यत्र विश्रमं व्रजति। मात्रमेयमिति लक्षणं कुलं तत्र मात्रमानमेय इति आहत्य सर्वं कुलं त्रेधा भवति, त्रिप्रकारं भवति। अस्य कुलस्य यत्र मात्रमानमेय लक्षणं कुलं एकः जागृतादि विशिष्टि स्थिति संहृति स्थिति विशिष्टि इति अवस्था, जागृत स्वप्न सुषुप्ति इति तृतीयम्, और अन्यत् किमासीत् त्रिषु धामसु मात्रमेय एतासां यत्र लयः भवति, विश्रमः भवति। तो अस्य यस्य विश्रमः तत्र प्रान्ततो यत्र प्रान्ततः येषाम् अवसाने सति यत्र विश्रमः भवति, तुरीयावस्था, हे अम्बिके तत्तव तत्पदम्। तो तत्पदं महद्भिः अनुपाख्यम् इति उच्यते, अवर्णनीयं वाचाम् अगोचरम्। तत्र रात्रिसूक्तेऽपि किं वर्तते, यानुच्चार्या विशेषतः अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः, तो सा अर्धमात्रा भवति अनुपाख्य और तुरीयावस्था भवति अनुपाख्य। सुषुप्त्यादिक धामत्रयापेक्षया चतुर्थं यद महद्भिः महापुरुषैः अनुपाख्य अवर्णनीयं वाचामगोचरम् इष्यते तादृशपदस्वरूपायै तुभ्यं ध्यात्वा नमस्करोमि स्तौमि च इति भावः। तो यथा योगः योगशास्त्रं चतुष्पादं, योगे चतुष्पादं किं भवति, समाधिपादः, योग समाधिपाद साधनपादः, विभूतिपादः, अन्यत् किं फल कैवल्यपादः, चतुर्थ कैवल्यपादः। एवं आगमशास्त्रमपि चर्या विद्या योग क्रिया भेदा चतुष्पादम्। चर्या चार इति पर्यायौ इत्थं सर्वत्र कुलदर्शनेषु शाक्तो योऽन्तःक्रमेण उदयः स्थितः स एव तत्तद् भूमिका विशेषैश्चक्र चक्र-चरी-रूपमास्थितैः संस्थानविशेषेण पूजितैः स्वस्वरूप प्रथा उन्मीलनाय चर्याक्रमेणापि क्रमार्थः उपासितव्यः। तो क्रम इत्यस्य चर्या अस्यापि क्रम एव, क्रमचतुष्टयः अन्यत्र तु उद्योगावभासन चरवणालङ्घ्रास इति क्रमचतुष्टयः, और अन्यत्र क्रमचतुष्टयः भवति चर्या विद्या योग क्रिया इति भेदेन क्रमचतुष्टयः। तो अत्र आदौ चर्या भवति, तदनन्तरं क्रिया भवति, तदनन्तरं विद्या भवति, तदनन्तरं योग। यथा वैदिकानाम् अपि एवम् एव ज्ञानेच्छा, तत्र सर्वादौ कर्म उपासना ज्ञान, तत्र चर्यां विहाय उपासना स्थानीयः विद्या, ज्ञानस्थानीयः योगः, क्रियास्थानीयः कर्म। तो एवमेव चर्यापि चार इति पर्यायः। इत्थं सर्वत्र कुलदर्शनेषु शाक्तो योऽन्तःक्रमेण उदयः स्थितः स एव तत्तद्भूमिका विशेष चक्र-चरी-रूपम् आस्थितैः अस्य संस्थान विशेषेण पूजितैः स्वस्वरूप प्रथा उन्मीलनाय चर्याक्रमेणापि क्रमार्थः उपासितव्यः। तो अत्र चर्या यथा वैदिकेषु नैष्कर्म्यं भवति, कर्मः कर्मणा बध्यते जन्तुः विद्यया च विमुच्यते,
अतः कर्म न कुर्वन्ति यतयः पारदर्शन एवम् आगमिके न भवति। आगममते चर्याक्रमेण अभिक्रमार्थः उपासितव्यः चर्याक्रमश्चानिवार्यः इति अन्यत् च तथैव प्रथमोदये द्रष्टव्यम्। तत्र नाम महानय प्रकाशे। महानय प्रकाशः पाठ्यक्रमे न स्वीकृतं, पुरा तु आसीत्। विद्यानाद इति अपि अनर्थान्तरम्। विद्यायाः अर्थ विद्यानाद इति अपि अनर्थान्तरं। तत्र विद्याया पर्याय नाद इति पर्यायः विद्या न भवति इति स्थापितं। चतुर्थान्यके नादः स्वात्मपरामर्श शेषता तद्विलोपनात्। स्वात्मपरामर्श शेषता नादस्य विलोपनात् स्वात्मपरामर्श शेषता परामर्शः अवसीयते। तत्पदार्थस्य अनात्मवस्तुवर्गस्य ध्यानेन विलोपनात् अपहस्तनात् स्वात्मपरामर्श शेषता नदनमात्र रूपत्वात् नाद। तत्र स्वात्मपरामर्श शेषता स्वात्मपरामर्शस्य शेषित्वं यत् भवति तस्य नाम नादः। स्वात्मपरामर्शस्य ज्ञानरूपो विद्या एव। विद्यायाः अनन्तरं नादः उदैति। योगश्चरुरिति एको अर्थः। तथा ही निर्बीज समाधौ शक्तिश्चरुरूपेण आत्मानं कुलेशाने परमशिवे समर्पयति। चरुः भवति यथा यज्ञादौ चरुः पुरोडाश इत्यादीनि अग्नौ आहुतयः प्रास्यन्ते वह्नौ समर्प्यन्ते। एवमेव स्वात्मानं विमर्शशक्तिः स्वात्मानं निर्बीज समाधौ चरुरूपेण आत्मानं चरुरूपेण भावयन् चरुरूपेण भावयन् परमशिवे समर्पयति। अर्थात परमशिवेन ऐक्यं बिभजुषी शक्तिः स्वयं तत्र स्वात्मानं प्रविलापयति। यतो हि पूर्वमेव विना भावभूता तत्र भेदं विहाय सा परमेश्वरेण ऐक्यं प्राप्नोति। अच्छा, ये आगतः मखिलेश कुमार महाभाग आगतः। तथा ही निर्विशक्ति रूपेण आत्मानं कुलेशाने परमशिवे समर्पयति। कुलेशाने परमशिवे स्वात्मानं सर्वत्र बहु स्वात्मानं यदा शिवः भैरवस्थानीयः शिवः शक्तिः स्वयं तस्तं भक्षणाय स्वात्मानं समर्पयति इति महानय प्रकाशस्य टीकायाम् अस्य निरूपितं। राजिकायां महानय प्रकाशे चतुर्थ उदये भुक्त्वा विश्वमशेषं तृप्तिं न यदा गतः कुलेशानः देव्या तदा स्वदेहश्चरुरत्र निवेदितः कुलाधिपतेः। संपूर्णं विश्वम् आत्मसात् कृत्वा इदानीं कुलेशानः तृप्तिं न गतः। ये उपनिषद सिद्धान्तस्य अपि आगमेषु समन्वयः भवति। क्षुत्पिपासे अनवावर्तेते तत्र एवं विधः देव्या तत्र स्वदेहश्चरुरत्र निवेदितः। तो चरु इति चर्यापर्यायत्वेन चरुः इति तत्र केवलम् अस्य अर्थान्तर ऊहे यद्वा आगमिकः नैरुक्तिका व्युत्पत्ति योगश्चरु इति एको अर्थः। तो चर इति धातुः कति एकादशतः अर्थाः सन्ति। चर धातुः चर भक्षणे चर गत्यर्थम् एवं अस्य कमपि अन्यतमम् अर्थम् आसाद्य योग इत्यस्य चरु इत्यस्य योग अर्थः अपि निष्पद्यते। तदुक्तं योगिनी हृदये नवचक्र निरूपिणी क्रियाशक्तिस्तु विश्वस्य मोदनात् द्रावणात् तथा तथैव चार राव चरु मुद्रा रूपैः चतुर्भिः। चारः चर्या, रावः ध्वनिः नादादि और मुद्रा चरुः स्वयं योगः। मुद्रा चार राव चरु मुद्रा रूपैश्चतुर्भिः प्रकारैः भिन्नक्रमैर्मातुरुपासनमागमशास्त्रैः
प्रसिद्धं तासु अग्रे वक्ष्यति चासु चतुर्विधासु उपासनासु मातुः क्रमभेदेन आकृतिः स्फुटा भवति इति आगम प्रसिद्धः। तो यम क्रमम् आसाद्य भगवत्याः आराधना क्रियते तैः तं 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 क्रमं तं तं तत्तत् अनुरोधेन भगवत्याः चतुर्विधा मूर्तिः क्रमभेदेन चतुर्विधा आकृतिः उपलभ्यते। चाररावचरुभिर्विभेदितैः चाररावचरुभिर्विभेदितैर् मुद्रया च यदुपासनं तव मुद्रया च यदुपासनं तव तद्वशेन भजते परम्पराम् तद्वशेन भजते परम्पराम् तावकी क्रमतया स्फुटा कृतिः। तावकी क्रमतया स्फुटाकृतिः। चतुर्विधा तव मूर्तिः विभक्ता। चार एकः चारः तत्र चारः नाम चर्या चर्या इति चारः चारः आचारः आसमन्तात् चर्यते इति आचारः। तो अत्र केवल चार रावः नादः नादश्रवणादिभिः अर्थात इदानीं भगवती क्रियाशक्त्यात्मिका कालशंकर्षिणी यदानीं चार रूपेण आराध्यते चार आचारादि विधौ कुलाचारः कुलाचारेण वीराचारेण यद्वा दिव्यभावम् आसाद्य भगवत्या आराधना क्रियते तदानीं भगवत्याः तदनुरूपं तदनुरूपा आकृतिर्भवति। रावः नादात्मिका तत्र अष्टविधा नादः श्रूयते तो तदानीं भगवत्याः नादानुसन्धानेन योगिनः यादृशीं भगवतीम् अनुसन्दधत् तस्या तदानीं भगवत्याः नादात्मकं रूपं भवति। चरुः यदानीं भगवती सम्पूर्णं विश्वं स्वस्मिन् प्रविलापयति स्वयं च स्वप्रकाशात्मनि परशिवे चरुबुद्ध्या यथा वह्नौ चरुः इत्यस्य आहुतिः प्रास्यते एवं स्वयं स्वात्मानं समर्पयति तदानीं भगवत्याः चरु इति रूपं। यज्ञादौ चरुभक्षणं तत्र दीक्षायां भवति बहु तत्र अनिवार्यं भवति। तंत्रसारे स्वच्छन्दतन्त्रे यद् दीक्षाविधाने प्रोक्तमासीत् द्विधा विभज्य पुनः तस्य द्विभागं कृत्वा एकं भागं स्वयम् आचार्यः अश्नाति अपरः भागः चरुः शिष्यः तत्र शिशुः अश्नाति। तत्र तस्मिन्नपि चरु इत्यस्मिन्नपि भगवत्याः तच्च भगवत्या एव रूपं मन्यते। तो अत्र चारराव इत्यत्र अर्थान्तरे चरुः नाम अत्र सम्पूर्णं यत्किमपि विश्वजातं भवति यत् तत् चतुर्धा भिन्ना भगवत्याः तत्तदुपासना भेदेन चतुर्विधं रूपं भवति। एकस्तु चारः चारुरूपः भवति यदानीं क्रिया इत्यादिभिः पूजन अर्चनादौ दिव्यभावम् आसाद्य यद्वा वीरोचितम् और तत्र दिव्योचितं भावम् आसाद्य यत्किमपि आचर्यते मातुः प्रसादनाय तदानीं तद्रूपं भवति चाररूपं। रावरूपं नादानुसन्धानेन आनन्दलक्षणमनाहतनाम्नि देशे नादात्मना परिणतं तव रूपमीशे अंतर्मुखेन मनस तव रूपमीशे आनन्दलक्षणमनाहतनाम्नि देशे नादात्मना परिणतं तरूपमीशे प्रत्यङ्मुखेन मनसा परिचीयमानं शंसन्ति नेत्रसलिलैः तत्र आनन्दस्य संप्लवः भवति। तेन आनन्दसंप्लवेन अश्रु रोमाञ्च स्वेद वैवरण्यादि सात्विक महासत्त्वस्य सात्विक भावः उत्पद्यते
तन्रूपा दशा जन्यते। तो एवं भगवतीम, ये एवं विधाम भगवतीम अधिगंतुम, राव अर्थात नादात्मिकाम भगवतीम एवं विधाम अधिगंतुम शक्नुवन्ति तयैव धन्याः तद्भगवत्या एव नादात्मकं रूपं मन्यते। तो रावः चरुः मुद्राशक्तिया क्रियाशक्ति यत्तदुपासनं तदवशेन क्रमदया स्फुटा, अर्थात चार राव चरु और मुद्रा इभ्यः एषां भेदेन चतुर्विध रूपेण ये भगवतीम् उपासते तेषां तत्तत् अनुरूपम अनुरूपा आकृति ही भगवती आसादयति। यत्तवोपासनं तदवशेन क्रमतया स्फुटा तत्तद् भेद भिन्नतया स्पष्टा तावकी त्वदीया आकृति ही स्वरूपम परंपरां गुरुशिष्ट परंपरा रूपम संप्रदायम भजते आश्रयता। तो अत्र चारुराव चरु मुद्रा इत्यादि स्वमनः कल्पितं पुस्तक निरीक्षणेन यैः अभ्यस्यते तत्र भगवत्या चतुर्विधाकृतिः नैव उपलभ्यते, किन्तु गुरुशिष्ट परंपरा कालकर्षिण्याः यदि तत्तदुपास्य दिव्याः यं कमपि रूपम् उपास्य तस्य गुरुक्रम गुरुशिष्यपदे स्थित्वा स्वयमेव सदाशिवः सदाशिवेन चारराव चरुमुद्रा इत्यादि विधो भगवत्या यच्चतुर्विधं रूपम् अधिगतं तमेव रूपं शिष्येषु सैव तमेव तानि एव रूपाणि शिष्येषु आदधाति। तो एवं अन्योन्य परंपरातः यत् प्राप्यते तस्यैव नाम संप्रदाय परंपरया यत् भगवतीमेवम् उपासते चर्यादि भेद भिन्नासु गुरुशिष्य परंपरासु अनुष्ठीयमानासु उपासनासु भिन्ना भिन्ना अथवाकृति क्रमेण स्फुटा भवति इति भावः। श्रवणम्। जी स्वामी चरण। मंगले त्वमसि वाक्चतुष्टये मंगले त्वमसि वाक्चतुष्टये या परा स्फुरति मूर्तिमण्डले या परा स्फुरति मूर्तिमण्डले सा प्रकाश सुखवृंद चक्रगा सा प्रकाश सुखवृंद चक्रगा नाद बिंदुलिपि मूर्तिरिज्यसे। नाद बिंदुलिपि मूर्तिरिज्यसे। भगवत्याः आगमान्तरेषु ज्ञानिनामानि प्रसिद्धानि तानि उल्लिख्य भगवत्याः तत्तत् नामानुकूलं स्वरूपं निरूप्यते महाकविना। उपरि किमासीत् कालकर्षिणी, तत्र कालकर्षिण्याः अत्र कालकर्षिणी स्तूयते। कालकर्षिण्याः वाक्चतुष्टयरूपेण मंगले मंगले त्वमसि वाक्चतुष्टय। मंगला नाम ये भगवत्याः कश्चित् रूपं वर्तते। अत्र अस्य उपजीव्यं मंगलादेव्याः मंगला भवति महानय प्रकाशे मंगला इति नामधेयः देवी उपासिता। मंगला नाम तस्य उपरि यथा रराटी इति नामधेये द्वारस्य उपरि नानाविधः चित्राकृतयः उल्लिख्यन्ते तस्यापि नाम मंगला भवति। तो तत्र प्रवेशद्वारे मांगल्यास्पदत्वात् मंगलास्पदत्वात् सा मंगला देवी तत्र आगमिक रहस्ये प्रवेश रूपेण तत्र मांगल्यम् अपि तत्र भंग्या सूच्यते। यस्य टीकाकारेणेव लिखितम्। मंगलादीन मंगलमध्या मंगलांतानि ग्रंथा प्रचक्षन्ते। परा पश्यन्ति मध्यमा वैखरी रूपे वाक्चतुष्टये शक्ति मूर्ति मंडल रूपे या मंगला शक्ति रूपा प्रधानीभूता वाक् स्फुरति सा प्रकाश चक्रगा सती नाद मूर्ति मंगला एव परावाक्। तो सा परावाक् प्रधान रूपा परावाक् और मंगला शक्ति रूपा और शक्ति मूर्ति मंडले परापश्यन्ति मध्यमा वैखरी रूपेण वाक्चतुष्टयम्। तत्र सुखमान सा एव भगवत्या
नादमूर्ति। पुरा राव इति प्रोक्तं चार राव चरुभिर्विभेदितैर्मुद्रया च यदुपासनं तव तत्र इदानीं राव इति रावरूपं स्तौति। परा पश्यन्ति मध्यमा वैखरी रूपे वाक्चतुष्टये शक्ति मूर्तिमंडल रूपे या मंगला शक्ति रूपा प्रधानीभूता परावाक् स्फुरति सा प्रकाश चक्रगा सती नादमूर्ति। सुखमानंद अनर्थांतरम। ये अनर्थांतरम इति ये अर्थांतरम अनर्थांतरम अनर्थांतरम शोभं भवति अशोभनं वा? शोभनं शोभनं अनर्था अर्थान्तरम् इत्येव स्वामी पद समीचीनम्। अर्थांतरं समीचीनम्। अनर्थांतरं तत्र मन्ये सुखमानंद इति कैश्चित् एवम् अपि अस्य अर्थः क्रियते तत् तस्य तत्र तत्र अश्लिष्टत्वात् तत् व्याव्रियते। अर्थेव अनर्थांतरम् इति असकृत् आवृत्तं व्याख्यात्रेण। परा पश्यन्ति मध्यमा वैखरी रूपे वाक्चतुष्टये शक्तिमंडल रूपे शक्तिमूर्तिमंडल रूपे या मंगला शक्ति रूपा प्रधानीभूता परावाक् स्फुरति सा च अत्र त्रिसृषु परावाक् स्फुरति। अस्मिन् मूर्तिमंडल रूपे यतोहि परादीनां तत्र परावाक् एव पश्यन्ति मध्यमा वैखरी रूपेण विवर्तते। अतएव परा पश्यन्ति मध्यमा पश्यन्ति वैखरी दशासु आपन्ना अपि परावाची तत्र तत्त्वतो अन्यथा परिणामः न भवति। सुखमानंद इत्यनर्थांतरम्। आनंद चक्रगा च बिंदुमूर्तिः वृंद चक्रगा च लिपिमूर्तिः यथा यथम नाद बिंदुमूर्तिश्च पश्यन्ती रूपा मध्यमा रूपा च सति मनसा ध्यायेन साधकैः युज्यते। आनंद चक्रे बिंदुमूर्तिः वृंद चक्रे लिपिमूर्तिः और आनंद चक्र बिंदु चक्र लिपिमूर्तिः त्रिप्रकारेषु भगवत्याः मूर्ति आनंद चक्रे बिंदुः और वृंद चक्रे लिपिमूर्तिः तत् यथा यथम नादमूर्तिः। लिपि इति क्वचित् पुस्तक पर्यायः अपि भवति, किन्तु अत्र यथा यथम नाद मूर्ति बिंदुमूर्तिश्च पश्यन्ति रूपा मध्यमा रूपा च सति मनसा ध्यानेन साधकैर्युज्यते। वैखरी रूपा लिपिमूर्तिश्च यंत्रबीज रूपा यंत्रादो बाह्योपचारे पूज्यत इति आगम प्रसिद्धम अर्थमुपन्यस्य स्वस्वरूपो वर्णनमुखेन मातरं स्तौति। बिंदुमूर्ति वृंद चक्रगा लिपिमूर्ति यथा यथम पुस्तक यंत्र बीज इत्यादि यंत्रादो यत्किमपि लिखितं तत्र लिपिः पुस्तकमपि लिपिमूर्तिः मन्यते। भगवत्याः मूर्तिः वरलिखितकरा लिपिः तत् पुस्तकपर्यायः पर्यायत्वेन आगमे व्यवह्रियते। वैखरी रूपा लिपिमूर्तिश्च यंत्रबीज रूपा यंत्रादौ बाह्योपचारैः पूज्यत इति आगमशास्त्र प्रसिद्धम् अर्थम् उपन्यस्य स्वस्वरूपो वर्णनमुखेन मातरं स्तौति। मंगले त्वमसि वाक्चतुष्टये मंगले त्वमसि वाक्चतुष्टये या परा स्फुरति मूर्तिमण्डले या परा स्फुरति मूर्तिमण्डले सा प्रकाश सुखवृंद चक्रगा सा प्रकाश सुखवृंद चक्रगा नाद बिंदु लिपि मूर्तिरिज्यसे नाद बिंदु लिपि मूर्तिरिज्यसे। मंगले इति संबुध्यन्तं परावाचम् उद्दिश्य प्रोक्तम्। हे मंगले तत्र परममंगलास्पदत्वात् कस्य परायाः परावाग् एव मंगलम्। हे मंगले त्वं वाक्चतुष्टये या परास्फुरति मूर्तिमंडले या परास्फुरति वाक्चतुष्टये एकास्तु परा वाक्चतुष्टय अंतर्भूता परा पश्यन्ति मध्यमा वैखरी रूपा।
एका परमेश्वर अविनाभाव भूता परावाग। या परमेश्वरा परा अविनाभाव भूता परावाग सा एव मंगला इति पदेन अत्र स्तूयते। द्वितीया परा अर्थात ईशत बहिर्मुखतया सशिक्षोन्मेष संपन्ना किं शिंबी कोशन्यायेन यदवा मयूरांडरसन्यायेन शब्दार्थयो ईशत तत्र उच्छलनावस्था तत्र सशिक्षोन्मेष वशात् उच्छूनतां प्राप्ता या परावाग सा परावाग वाक्चतुष्टये अंतर्भूता। तो या परा हे मंगले अर्थात या परमेश्वर विना भाव भूता परावाग त्वमसि वाक्चतुष्टये या परा वाक्चतु परा पश्यन्ति मध्यमा वैखरीषु या परावाग चतुर वाचसु या अंतर्भूता परावाग सा तया रूपेण मूर्तिमंडले भवति स्फुरति। सा प्रकाश सुख चक्र आनंद चक्र प्रकाश चक्र वृंद चक्र इति त्रिप्रकार चक्राणि सन्ति। तत्र एतेषां महर्षमण्डल मंजर्यामपि एतेषां अस्य गाथासु आसाम् उल्लेखः वर्तते। येषां वृन्दानां वृंदचक्र प्रकाश चक्र और तृतीयं आनंद चक्र। हृदय आनंद चक्रम भवति और नाभौ प्रकाश चक्रम नाभौ वृंद चक्रम एवं येषां चक्राणाम् अपि क्वचित् स्थितिः तत्र आगमे प्रोक्तं। परावाङ् मूलचक्रस्था परावाङ् मूलचक्रस्था पश्यन्ति नाभिसंस्थिता हृदय मध्यमा गेया वैखरी कंठ देशगा। तो प्रकाश आनंद वृंद चक्र आनंद अनाहत चक्र इति प्रकाशः भवति महानय प्रकाशे प्रोक्तं। प्रकाश चक्र आनंद चक्र रूपे तु महानय प्रकाशे षष्ठोदये उक्ते वृंद चक्रमपि तत्रैव सप्तमोदये उपदिष्टं। पद्यार्थस्तु हे मंगले वाक्चतुष्टये तद्रूपे मूर्तिमंडले शक्तीनां मूर्तिमंडल रूपे या परावाक् स्फुरति सा त्वमसि। सा परावाक् प्रकाशानंद वृंद रूप चक्र तयताम प्रकाश आनंद वृंद रूप चक्र त्रय गता सती पश्यन्ती रूपा नादमूर्ति मध्यमा बिंदु रूपी वैखरी लिव मूर्ति यथा संभवम मनसा बाह्योपचारेर्वा इज्यसे पूज्यसे इति। तो भगवत्याः स्वरूपम इदानीं आदौ कालसंकर्षिणी भगवत्याः स्वरूपं तत्र चर्या इत्यादि पंचचर्या राव इत्यादि चराराव चारराव चरु मुद्रा इति भेदं गतायाः कालकर्षिण्याः उपासनां स्तुतिं विधाय इदानीं मंगला इति मंगलानां भगवती अस्य उपजीव्याः मंगला भगवत्याः महानय प्रकाशे सर्वादौ एव स्तवनं वर्तते। सा मंगला वाक्चतुष्टय रूपिणी और सा परावाग रूपिणी मूलनाभि हृदय कंठ स्थानेषु स्थितायाः या स्थिताः सा नाद बिंदु रूपिणी और वैखरी लिपि मूर्ति। अत्र वैखरी लिपि मूर्ति लिखितम् अपि मन्ये वैखर्याः एव पर्यायः मन्यते। तो एवं ईदृशी मूर्तिं यथा संभवं मनसा एव यत्र लं हम यंग रंग वंग इति बीजाक्षर पूर्वक मानसोपचारैः यद्वा बाह्योपचारैः गंधाक्षत पुष्प धूप दीप नैवेद्यादिभिः इज्यसे पूज्यसे इति इति भगवत्याः पारमार्थिकं रूपं वाक्चतुष्टयात्मकं रूपं मंगला भगवत्याः प्रतिपाद्य तस्य स्तवनं क्रियते कालिदासेन। इति कालिदासकृत चिदगगनचन्द्रिकायां द्वितीयो विमर्शः समाप्तः। अस्य तृतीयः विमर्शः आद्यचित्प्रसरमूर्तिमम्बिके पीतताम्भवत् सकृतास्पदाम् अक्षयं शिवोपास्य तज्जनः शक्तिचक्रजनितः प्रमुच्यते भगवत्याः उपासनायाः
शिवोपास्तौ और तस्य शिवस्य उपासनया मोक्षः इति फलं भवति इति श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततम् पंचकृत्य विदायिने चिदानंद घनस्वात्म परमार्थावासिने नारायण प्रणमते स्वामी नारायण नारायण।